प्रधानरसः ह्यः अपि अद्यापि। रे निखिल, कियत् हससि? तव चलभाषे चित्रपटः प्रवर्तते वा? सराफमहोदयस्य उत बेर्डेमहोदयस्य? अये, अशोकलक्ष्मीकान्तयोः कालखण्डः व्यतीतः। ज्वानीराजपालयोः कालखण्डः अपि नास्ति। अयं कालखण्डः तु अतिलघुपटस्य कालखण्डः। इदं शतकं तु सम्पादितपटानां शतकम् अस्ति। विनोदः अपि प्रत्येकस्मिन् शतके आसीत्। प्रथमं कोण्डके महोदयः, सूर्यकान्तमहोदयः, तदनन्तरं पुलदेशपाण्डे महोदयः, लक्ष्मणदेशपाण्डे महोदयः, प्रभावळकर महोदयः, अशोकलक्ष्मीकान्तौ एते महामहोदयाः विनोदनिर्मितिं कुर्वन्ति स्म। अद्यतन द्वौ चित्रपटदृश्यौ अथवा चित्रदृश्यं चित्रगीतञ्च एकत्रीकृत्य विनोदनिर्मिति भवति। तदर्थम् आधुनिकचलभाषाः तथा अन्तर्जालं साहाय्यं कुरुतः। विनोदः, हासः परिवर्तितः अधुना। हा, धिक् धिक्। किं विनोदनिर्मिति एतावती अधोगता? पुरा तु संस्कृतनाटकेषु विनोदनिर्मितिं कर्तुं विदूषकाः वर्तन्ते स्म। तैः कृता विनोदनिर्मिति नैसर्गिका तथा उच्चतमा अस्ति स्म। संस्कृतभाषायां सुभगाः विनोदाः सन्ति स्म। काव्यशास्त्रविनोदेषु विविधाः प्रहेलिकाः, अन्तरापाः, अपह्नुतयः, कूटप्रश्नाः, समस्यापूर्तयः, हास्योक्तयः कति प्रकाराः सन्ति। अये, मनोरञ्जनं महत्त्वपूर्णं, न तु तस्य मनोरञ्जनस्य साधनम्। पुरातनेषु नाटकेषु विदूषकाः विनोदनिर्माणं कुर्वन्ति स्म, किन्तु तान् विनोदान् आधुनिकाः युवकाः नैव अवगन्तुं शक्नुवन्ति। अत एव तेभ्यः तत्प्रकारकाः विनोदाः न रोचन्ते। तत्र तेषां दोषः नास्ति एव। विनोदबुद्ध्यां परिवर्तनं भूतम् इत्येव सत्यम्। एतावत् परिवर्तनं? कुत्रचित् एते युवकाः अश्लाघ्यान् घटकान् अपि विनोदी कुर्वन्ति। तत्र अपि मनोरञ्जनं चिन्वन्ति। एतत्तु भयङ्करम् अस्ति। न हि, मा भैषिः। आवयोः संस्कारमूल्यानि निखिलं विचारप्रदूषणात् रक्षयन्ति एव। निखिलः श्लाघ्य अश्लाघ्यस्य वर्गीकरणं सम्यक् जानाति। निर्मलविनोदः कीदृशः इदमपि विजानाति, नात्र संशयः। किं भोः, चित्रपटः समाप्तः वा? किं नाम अस्ति तस्य चित्रपटस्य? न हि तात, मया पॉज कृतः। अस्तु, अद्यतन विनोदः अधोगतः इति युवां मन्यते, किन्तु विनोदः किमर्थम् अधोगतः इति न चिन्तितं युवाभ्याम्। जनानाम् आकलनम् अधोगतम्, अतः विनोदः अपि अधोगतः। उदाहरणार्थं मृच्छकटिके नाटके विदूषकः वदति, स्नेहाभावात् तु दीपोऽपि न प्रज्वलितः, कथं मनुजस्य मनः प्रज्वलति? इत्यत्र स्नेह इत्यस्मिन् शब्दे श्लेषः कृतः तेन, तस्मात् विनोदः निर्मितः। किन्तु अत्र हास्यं न उत्पतति, अतः अयं विनोदः नीचः इति तादृशाः मन्यन्ते। अन्यस्मिन् विनोदे कविता सुभाषितमाध्यमेन विनोदः कृतः। इदानीं स्वयमेव पश्य। मिथ्याप्रशंसकानां कृते एकः श्लोकः विरचितः। उष्ट्राणां विवाहेषु मन्त्रान् गायन्ति गर्दभाः, परस्परं प्रशंसन्ति अहो रूपम् अहो ध्वनिः। अर्थगर्भः खलु। अत्र हास्यं न उत्पतति, अतः एषः नीचः विनोदः। सत्यं वा? अथ किं? यत्र हास्यरसः उत्पद्य आनन्दः जायते, उदरे पीडा भवति, मनसः चिन्ता शून्यी भवति, सः एव उत्कृष्टः इति मन्ये। भवतः उदाहरणे यः विनोदः अस्ति तत्र इदं भवति वा? न हि वत्स। यद्यपि उपरि उक्ते विनोदे
एतानि चिह्नानि न सन्ति तथापि सः विनोदः निर्मलः। केचन विनोदाः अल्पकालिकाः, तत्र पुनः पुनः न कोऽपि हसति, किन्तु तथापि सः विनोदः उत्तमः इति मन्ये। यथा एकः विख्यातः विनोदः अस्ति, जानासि वा? मोदकैस्ताडय माम्। अम्ब, किम् अत्र विनोदः अस्ति? मया तु प्रथममेव श्रुतः एषः। विख्यातः विनोदः एषः। यः व्याकरणं जानाति, सन्धिविग्रहौ जानाति, स एव एनं विनोदनं ज्ञातुं शक्नोति। शृणु। एकः नृपः आसीत्। तस्य महिषी भाषाप्रवीणा विदुषी आसीत्। एकदा तौ जलविहारार्थं जलाशयम् अगच्छताम्। नृपः महिष्यां जलबिन्दुं क्षेप्तुं प्रारभत। राज्ञीं शैत्यम् अबाधत्, अतः सः अवदत्, मोदकैस्ताडय माम्, कृपया मोदकैस्ताडय माम्। तत् श्रुत्वा चकितः राजा सेवकान् मोदकान् आनीतुम् आदिशत्। तैः मोदकैः ताडयितुं सः ऐच्छत्। तदा स अवदत्, भो राजन्, शैत्यं मा बाधेत् इति विचिन्त्य मोदकैस्ताडय माम्, अर्थात् मा उदकैः ताडय माम् इति वक्तुकामा आसम्। सुष्ठुः विनोदः, किन्तु वारं वारं हास्यं न उत्पद्यते। केचन जनाः स्वस्य प्रत्युत्पन्नमत्या हास्यनिर्मितिं कुर्वन्ति। तथापि आधुनिकाः विनोदाः अधोगताः इति मन्ये। मा अपचिन्तयतु कृपया। आधुनिकाः विनोदाः न केवलं लिखिताः, तत्सहितं दृक्श्राव्याः अपि सन्ति। यथा मया दृष्टः अतिलघुपटः। अन्तर्जाले अपरः प्रकारः अपि दृश्यते, येन मनोरञ्जनं भवति। उदाहरणार्थं व्यङ्गचित्राणि, सम्पादितचित्रविनोदाः अर्थात् मीम्स्। तेषु केवलं विनोदनं चित्वा मनःशूलानि न्यूनीकुर्यात् इति मन्ये। निखिल, दृक्श्राव्यप्रकारे एकपात्रविनोदाः, एकपात्रप्रयोगाः अपि सन्ति। तत्र अपि उत्तमाः विनोदाः सन्ति। आम्, अहं जानामि। अम्ब, किञ्चित् कालात् पूर्वं त्वं काव्यशास्त्रविनोदविषये किम् उक्तवती? काव्यशास्त्रविनोदेषु सुभाषितानि चमत्कृतिपूर्णानि, तेषां रचना हास्यपूर्णा, हृद्या च। मह्यं तु एतादृशाः विनोदाः एव रोचन्ते। मम एकः प्रियविनोदः अस्ति। तस्मिन् विनोदे जनानां मनोरचना दृश्यते। केचन मनुष्याः प्रकृतिसुभगाः, सौन्दर्यप्रियाः, किन्तु केचन जनाः सौन्दर्यं न अवगच्छन्ति। तयोः भेदः कविना हास्योक्तिमाध्यमेन प्रदर्शितः। एवं वा? तर्हि किमपि उदाहरणमपि श्रावय। निश्चयेन। इदानीं सम्यक् शृणु। कस्त्वं लोहितलोचनास्य चरणो हंसः, कुतो मानसात् किं तत्रास्ति? सुवर्णपङ्कज वनान्यम्भः सुधासन्निभं, रत्नानां निचया प्रवालमणयो वैडूर्यरोहः क्वचित्। क्वचिज्जम्बुकाः किमु न सन्ति? न इति बकैः आकर्ण ही कृतम्। अर्थात बगळे विचारतात, अरे तांबडे डोळे, तांबडी चोच, तांबडे पाय असलेल्या पक्ष्या, तू कोण आहेस रे? मी हंस आहे. तू कुठून आलास बरं? मी मानस सरोवरावरून आलोय. तिथं काय काय असतं रे? सोनेरी कमळांचे ताटवे, अमृतासारखे पाणी, रत्नांच्या राशी, वैडूर्याचे कोंब. आहाहा. काय रे, तिथे शिंपले असतात का? नसतात बुवा. काय, शिंपलेच नसतात? साधुः देवभाषायाम् अपि शोभनाः विनोदाः वर्तन्ते इति नैव ज्ञातवानहम्। अथ किम्? एतत्तु केवलम् एकम् उदाहरणम्। एतादृशाः नैके विनोदाः खलु। अंब,
अहम् एतान् विनोदान् अन्तर्जाले लिखामि, मम मित्रमण्डले प्रसारयामि, ते अपि निर्मलविनोदान् पठिष्यन्ति। वत्स, आधुनिकाः विनोदाः अपि अस्माकं मनोरञ्जनं कुर्वन्ति, न अत्र संशयः। किन्तु जीवने सुवर्णमध्यः महत्त्वपूर्णः। मनोरञ्जनं भवति, अतः आदिनं चलभाषं न पश्येत्। किं रे, अवगच्छसि किल? अवगतं मातोश्री, अवगतं, मया अवगतम्। इदानीं भोजनोत्तरं तूष्णीम् अध्ययनं करोमि। सत्यमेव, हास्यरसस्य स्वरूपं तु काले काले परिवर्तयति। तत्र वयं तत् प्रत्येकं स्वरूपं सादरं स्वीकुर्मः, आनन्दं वितरामः।